ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे किं किं यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हलन्तनपुंसकलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे तत्र सर्वादौ वयं यकृत् इति तकारान्तः यः शब्दः तच्छब्दस्य रूपाणि पठितवन्तः। ततः शकृत् इत्यपि तत्र अन्यः कश्चन शब्दः तकारान्तत्वेन अस्माभिः पठितः। यकृत् यकृति यकृन्ति इति पदेव शकृत् शकृति शकृन्ति इत्यादीनि रूपाणि साधितानि। तत्र यकृत् शब्दे अपि शसादौ नाम यकृत् शब्दस्य अपि शसादौ विभक्तौ परतः यकन् इति आदेशः विकल्पेन शकृत् इत्यस्य च शकन् इति आदेशः विकल्पेन अस्माभिः दृष्टः। यकानि शकानि इत्यादीनि अपि रूपाणि तत्र साधितानि। ततः दाधातोः ददत् इति रूपं यत् पुल्लिङ्गे साधितं तस्य नपुंसकलिङ्गे अपि रूपसिद्धिः कृता। तत्र ददत ददति इति प्रथमविभक्तेः एकवचने द्विवचने च रूपं साधितं। बहुवचने तत्र विकल्पेन नुमागमार्थं वानपुंसकस्य इति सूत्रं पठितम्। अभ्यस्तात् परः यः शता तदन्तस्य क्लीबस्य नुं वा स्यात् सर्वनामस्थाने इति तत्र सूत्रस्य अर्थः दृष्टः। ददन्ति ददति इति रूपद्वयं बहुवचने लब्धम्। अन्यानि च रूपाणि अपि अत्र उक्तानि। ततः तुदव्यथने धातोः शत्रुप्रत्यये तुदत् इति शब्दः यः सिद्धो भवति तत्र द्विवचने बहुवचने च विकल्पेन नुमः निमित्तं सूत्रम् आरब्धम्। आच्छीनद्योर्नुं तस्य अर्थः दृष्टः। अवर्णात् अङ्गात् परः यः शतुः अवयवः तदन्तस्य अङ्गस्य नुं वा स्यात् शीनद्योः परतः इति। तुदन्ति तुदति इति तत्र रूपद्वयं साधितं। बहुवचने तु न, बहुवचने तु सर्वनामस्थाने च असम्बुद्धौ इत्यनेनैव नुं सिद्धो भवति। शी सर्वनामस्थानम् इति कारणात् अतः शी परतः एव श्यां परतः एव तत्र विकल्पेन नुम् अस्माभिः दृष्टः। तदनन्तरं भात् इति अग्रिमः तकारान्तः शब्दः स्वीकृतः। भान्ति भाति भान्ति नाम भात भान्ति भाति भान्ति इत्यादीनि रूपाणि दृष्टानि। ततः पचधातोः शत्रन्तः प्रयोगः दृष्टः। तस्य नपुंसकलिङ्गे पचत् इति रूपं भवति। ततश्च तत्र द्विवचने नित्यतया नुं भवतु एतदर्थं शप्ष्यनोर्नित्यम् इति सूत्रम् अग्रे पठितम्। तत्र शप्ष्यनोः आतः यः शतुः अवयवः तदन्तस्य नित्यं नुं स्यात् शीनद्योः परतः इति सूत्रस्य अर्थः दृष्टः। अतः तत्र पचन्ति इत्येव प्रयोगः द्विवचने।
पचति इति न। बहुवचने तु शौ परतः षिसर्वनामस्थानम् इत्यनेन सर्वनामस्थानसंज्ञा भवति इति कृत्वा तत्र सर्वनामस्थाने च सम्बुद्धौ इत्यनेन द्वित्वं नुमागमः भवत्येव इति तत्र पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। शप्ष्यनोर्नित्यम् आच्छीनद्योर्नुम् इत्यनुवर्तते, नाभ्यस्ताच्चतुः इत्यतः शतुरित्यनुवर्तते, अवयव इति चाध्याह्रियते, तदाह शप्ष्यनोरादित्यादिना पचन्ति इति औङ्श्यां नुमिरूपं, पचन्ति इति जश्शसोः शौ सर्वनामस्थानत्वान्नुमिरूपम् इति इमाः पङ्क्तयः व्याख्यायां पठिताः। पचतशब्दस्य च रूपाणि उक्तानि। एतावान् विषयः अस्माभिः गते पाठे पठितः। अधुना अयञ्च 12 पाठः हलन्तनपुंसकलिङ्गप्रकरणस्य प्रवृत्तोऽभूत्। अधुना हलन्तनपुंसकलिङ्गप्रकरणस्य 13 पाठः आरब्धः भवति। तत्र 13 अस्मिन् पाठे दिवधातोः शत्रन्तप्रयोगे शत्रुप्रत्यये सति दीव्यत् इति यद्रूपं सिद्धं भवति तस्य विषये अस्माभिः चर्चा कर्तव्या वर्तते। कुतः? यतोहि शप्ष्यनोर्नित्यम् इत्यत्र किमुक्तं? शप्ष्यनोः आतः परः शतुः अवयवः यः तदन्तस्य नुम् इत्युच्यते। कदा? शीनद्योः परतः। शी अपि च नदी संज्ञकः वर्णः परतः भवति। शी इति नपुंसकलिङ्गस्य विषयः भवति प्रकृते, अतः अत्र नुमः विकल्पः उच्यमानः वर्तते। नदीविषयकानि उदाहरणानि तु स्थलान्तरे वक्ष्यन्ते प्रायः इत्यपि उक्तमेव। तत्र शपः अकारात् परतः यः शतुः अवयवः तदन्तस्य नित्यं नुं स्यात् इत्यस्य तु उदाहरणं पचन्ति इति दृष्टम्। अधुना श्यनः आतः परः शतुः अवयवः एवं खलु तदन्तस्य नित्यं नुं स्यात् इत्यस्य उदाहरणं द्रष्टव्यं वर्तते। आदौ तत्र दीव्यत् इति शब्दस्य सिद्धिं कथयति व्याख्याता। कथयति दीव्यदिति कथयति। दिवुधातोः एवं खलु दिवादिगणस्य प्रथमः एव धातुः पठितः भवति। दिवुक्रीडा विजिगीषा इत्यादिषु अर्थेषु तत्तिङन्तेषु अस्माभिः इतोपि विस्तरेण पठिष्यते। कथयति दिवुधातोः लटः शतरिशन् एवं खलु। दिवुधातोः लट् प्रत्ययो विधीयते, तस्य स्थाने शतृ प्रत्ययः आदिश्यते। शन् इति विकरणप्रत्ययः भवति धातोः। अतः दिव या अत् अर्थात् शतुः अत् इति लब्धः वर्तते। शतुः इति संज्ञानन्तरम् अत् इति लब्धः वर्तते। ततः हलिच इति दीर्घः। हलिच इत्यनेन दीर्घः भवति, नाम तद् दिव् इत्यत्र यः इकारः वर्तते तस्य दीर्घो भवति। अतः दीव् या अत् पररूपम् एवं खलु, तदपि वक्तव्यं। दीव्यत्, यतोहि दीव्य इत्यत्र यकारोत्तरवर्ती यः अकारः, शतुः च यः अकारः, तयोः पररूपेण भाव्यम्। अतः दीव्यत् तदेव कथयति। दीव्यच्छब्दात् स्वमोर्लुगिति भावः, स्वमोर्लुग् भवति। अग्रे कथयति दीव्यन्ति इति। तर्हि प्रथमपुरुषस्य एकवचने दीव्यत् इति रूपम् आयातम् एवं खलु। कथयति औङः श्यां नुमि, नाम तत्र औ प्रत्ययः परतः भवति द्विवचने, तस्य स्थाने शी इति भवति नपुंसकाच्च इ इति अवशिष्यते। नुमि रूपं
श्याङ् नुमि रूपं कथयति शप्स्यनोः इति नित्यं नुमिति भावः। शप्स्यनोर्नित्यमित्यनेन नित्यतया नुं भवति। अतः दीव्यनत दीव्यन्ति इति रूपं सिद्धं भवति द्विवचने। बहुवचनस्यापि रूपं मूले प्रदत्तं दीव्यन्ति इति। तत्र कथयति जश्चसोः शौ सर्वनामस्थानत्वात् नुम् इति भावः। सम्यक्। जस् परतः भवति, तस्य स्थाने जश्चसोः शिः इत्यनेन शि इति आदेशः क्रियते। सर्वनामस्थाने च सम्बुद्धौ इत्यनेन च तत्र नुम् भवति। अतः पचनत् इ पचन् क्षन्तव्यं दीव्यन् त इ दीव्यन्ति इति बहुवचने च रूपं भवति। तर्हि प्रथम दीव्यत दीव्यद् दीव्यन्ति दीव्यन्ति। सम्बोधनं हे दीव्यत हे दीव्यद् हे दीव्यन्ति हे दीव्यन्ति हे दीव्यन्ति। एवं खलु। द्वितीया दीव्यत दीव्यद् दीव्यन्ति दीव्यन्ति। तृतीया दीव्यता दीव्यद्भ्यां दीव्यद्भिः। चतुर्थी दीव्यते दीव्यद्भ्यां दीव्यद्भ्यः। पंचमी दीव्यतः दीव्यद्भ्यां दीव्यद्भ्यः। षष्ठी दीव्यतः दीव्यतोः दीव्यतां। सप्तमी दीव्यति दीव्यतोः दीव्यत्सु इत्येवं रूपाणि अत्र भवन्ति। व्याख्याता कथयति इति तान्ताः नाम तकारान्ताः शब्दाः अपि अत्र सम्पन्नाः भवन्ति। अपि च तकारान्तशब्दव्याजेन अस्माभिः नुमागमस्य महती काचित् व्यवस्था अत्र ज्ञाता वर्तते। अत्र आच्छीनद्योर्नुं शप्स्यनोर्नित्यम् इत्यनयोः अग्रिमप्रकरणेषु अपि महती अपेक्षा भविष्यति, यत्र नदीसंज्ञकः शब्दः परतः अस्माभिः चर्चयिष्यते। तत्र आच्छीनद्योः नाम अत्र शीपरतः एव उदाहरणानि दृष्टानि, नदीपरतः तु उदाहरणानि अग्रे आगमिष्यन्ति। सम्यक्। अतः अस्य सूत्रद्वयस्य अर्थः सूक्ष्मतया अस्माभिः बुद्धौ करणीयः, स्थापनीयः भवतु नाम। इदानीम् अग्रे कथयति व्याख्याता अथ पकारान्ता निरूप्यन्ते। नाम पकारान्तानां निरूपणम् अधुना कुर्मः इति। स्वपिति कथम् अयं शब्दः स्वप् इति सिद्धो भवति। तत्र कथयति सुशोभना आपः यस्मिन् सरसि। सरः सरसि सरांसि नपुंसकलिङ्गे भवति खलु। तर्हि शोभनाः आपः, आपः नाम तदेव जलं। यस्मिन् सरसि नाम यस्मिन् तडागे तत् सरः स्वप् भवति कथयति। तर्हि तदेव शोभनार्थे सु इति तत्र पदं प्रयुज्यते। आपः इत्यत्र मूलतः अप् इति शब्दो भवति। सु अप् बहुव्रीहि समासः भवति। सु अप् यणसन्धिः भवति, स्वप् इति आयाति। एवं खलु। तत्र तदेव सुप्रत्ययः आयाति। स्वमोर्नपुंसकात् इत्यनेन तस्य लोपः भवति। तदग्रे कथयिष्यति। ततः पूर्वं कांश्चन विचारान् कथयन्नस्ति। ऋक्पूरब्धूः पथामानक्षे इति समासान्तस्तु न भवति। अग्रे पठिष्यते इदं सूत्रं समासान्तेषु। तेन समासान्त अप्रत्ययः विधीयते। अ इति प्रत्ययः नाम अकाररूपः प्रत्ययः विधीयते। सः तु अत्र न भवति। कुतः? न पूजनात् इति निषेधात्। अत्र अयं नाम पूजनवाचकः शब्दः वर्तते। कः? स्वप् इति। तत्र एकं वार्तिकमपि अग्रे पठिष्यते। स्वतिभ्यामेव नाम सु अपि च अति एते इति एतेभ्यः परतः विद्यमानात् अपि परतः समासान्तः प्रत्ययः न भवति इति सर्वम् अस्माभिः अग्रे पठिष्यते। समासान्तनिरूपणवेलायां पठिष्यते। अतः अत्र स्वप् पुनः समासान्तं प्रत्ययम् अरूपमपि विधाय स्वपं स्वपे स्वपानि इत्यादीनि रूपाणि भवन्ति इति तु न शङ्कनीयं। यतोहि समासान्तप्रत्यय एव अत्र न भवति। यतोहि न पूजनात् इति समासान्तस्य निषेधः अग्रे उक्तः वर्तते। अन्यत्र तु ऋक्पूर्वब्धूः पथामानक्षे इत्यनेन समासान्तः भवितुम् अर्हति इत्युच्यते। अपि च
द्व्यन्तरूपसर्गेभ्योपईत् इति एकं सूत्रमग्रे पठिष्यते। समासान्तेषु एव तत्र उच्यते। नैव समासप्रपञ्चननिरूपणसन्दर्भे एव तत्र तेन ईदादेशः उच्यते। द्व्यन्तरूपसर्गेभ्योपईत् नाम तत्र द्विः अन्तर् इति द्वाभ्यां शब्दाभ्याम् उपसर्गाच्च उत्तरस्य अप् इति यः शब्दः भवति तस्य ईकारादेशः भवति। नाम अप् इत्यत्र यः अकारः वर्तते तस्य स्थाने ईकारादेशः भवति। द्वीपम् इत्यादीनि रूपाणि साध्यन्ते। अतः प्रकृतेपि स्वप् इत्यत्र सु अप् इत्यवस्थायाम् अप् इत्यस्य स्थाने यः अकारः अप् इत्यस्य यः अकारः वर्तते तस्य अकारस्य ईकारः भवतु। सु ईप् स्वीप् इति रूपं स्यात् इति उच्यते पूर्वपक्षेण, परन्तु तथा न भवति। तस्य कृते उच्यते द्व्यन्तरूपसर्गेभ्योऽपि ईत् इति न भवति। कुतः? तत्र अपः इति कृतसमासान्तग्रहणात्। यद्भोः द्व्यन्तरूपसर्गेभ्योपईत् तत्र अप इति समासान्तस्य ग्रहणं कृतं वर्तते। नाम तेन ईत्वं तत्रैव करिष्यते यत्र अपशब्दः नाम अप् अप् इति पकारान्तः शब्दः समासान्तः भवति। द्वीप इत्यादिषु प्रकृते तु समासान्तः नास्ति। प्रकृते तु न पूजनात् इत्यनेन समासान्तस्य निषेधः खलु उच्यते। अतः अयम् ईदादेशः अपि अत्र अकारस्य स्थाने न शङ्कनीयः इति भावः। ततः कथयति स्वप्शब्दात् स्वमोर्लुग् इति भावः। सम्यक्। स्वमोर्लुग् इत्यनेन सुप्रत्ययस्य लोपः भवति, पदान्तजस्त्वं भवति। स्वप् स्वब् इति रूपद्वयं लभ्यते। नाम पदान्तजस्त्वात् पुनः विकल्पेन चर्त्वं भवति। स्वप् स्वब् इति रूपं च लभ्यते प्रथमाविभक्तेः एकवचने। द्विवचने स्वपी इति भवति। कथयति औङः श्यां रूपं। कथयति असर्वनामस्थानत्वात् ननुमिति भावः। एवं खलु। नाम सर्वनामस्थाने च सम्बुद्धौ इत्यनेन नुं न भवति। अतः स्वपी इत्येव द्विवचने रूपं भवति। अर्थात् सरः सरोद्वयम् एवं खलु। ययोः आपः शोभनाः वर्तन्ते। अस्तु, इदानीं बहुवचने कथयति जश्शसौः शौ नाम जश्शसोः शि इत्यनेन शि इति आदेशः क्रियते, तस्य इ अवशिष्यते। तत्र कथयति स्वप् इ इति स्थिते अप्तृन् इति दीर्घे अप्तृन् दृचस्वसृनिद्रि इत्यादिना दीर्घे का स्थितिः जाता? स्वाप् इ। कथयति झलन्तलक्षणनुमि एवं खलु। तत्र नपुंसकस्य झलजः एवं खलु। सर्वनामस्थानप्रत्ययः परतः यदा भवति तदा एवं खलु। इत्येव तेनापि उच्यते खलु। परन्तु कथयति झलन्तलक्षणनुमि। अस्तु, पश्यामः। नुं जातः स्वाप् न स्वान् पु इ एवं खलु। अनुस्वारे नाम नकारस्य अनुस्वारः स्वाम्प् इ परसवर्णे नाम अनुस्वारस्य मकारः परसवर्णत्वेन आयाति। स्वाम्पि इति वक्ष्यति। परन्तु एकः विषयः सत्यं सर्वनामस्थानपरकत्वं लभ्यते खलु। अतः नपुंसकस्य झलचः इति आयाति। यतो जश्शसोः शि इत्यनेन शि यः आदेशः कृतः तस्य शि सर्वनामस्थानसंज्ञा शि सर्वनामस्थानम् इत्यनेन सर्वनामस्थानसंज्ञा भवति। द्विवचने सर्वनामस्थानसंज्ञा न भवति। अतः झलन्तलक्षणं न प्रवर्तते। अतः तत्र स्वपि इत्येव रूपं भवति। कथयति एवं रीत्या नाम प्रक्रियां सामान्यतया आदौ कथितवान् व्याख्याता इति रूपं स्वाम्पि इति रूपं वक्ष्यते बहुवचने। कथयति तत्र अप्तृन्तृचिति दीर्घं बाधित्वा एवं खलु।
परत्वात् नित्यत्वात् च नुमि कृते, परत्वात् नित्यत्वात् च नुमि कृते, एवं खलु। नाम तत्र अप्तृन्तृच् इति पूर्वशास्त्रं वर्तते, नपुंसकस्य झलचः इति परशास्त्रं वर्तते, नित्यशास्त्रं चापि वर्तते इति कथयति कृते अकारस्य उपधात्वाभावात्। नाम इदानीं दीर्घः नास्ति तर्हि नुममेव आदौ कुर्मः। का स्थितिः जायते? स्वनप् इ, एवं खलु, स्वनप इ। तर्हि किं भवेत्? नाम अकारः यः वर्तते, वकारोत्तरवर्ती अकारः, तस्य उपधात्वं न लभ्यते। यतोहि तस्य दीर्घः यदि कर्तव्यः तर्हि अप्तृन्तृच् इत्यस्य कृते उपधावर्णः अपेक्षितः वर्तते, नाम उपधात्वेन अपेक्षितः वर्तते। कथयति उपधात्वाभावात्, नाम उपधात्वमेव नास्ति तर्हि कथं दीर्घः इत्यतः आह, तर्हि दीर्घः कथं वा भवितुमर्हति, एवं खलु। तर्हि तु स्वम्पि इति रूपं खलु स्यात् इत्यतः आह किमाह नित्यादित्यादिः मूले अवलोक्यताम्। नित्यात् परादपि नुमः प्राक् अप्तृन्तृच् इति दीर्घः, नाम नित्यापेक्षयापि, नाम नित्यः अस्ति नुम् नपुंसकस्य झलचः, परोऽपि वर्तते। नित्यता कथं? कृताकृतप्रसङ्गी यः विधिः सः नित्यः, नाम अप्तृन्तृच् इत्यनेन दीर्घः क्रियते वा न वा क्रियते, तथापि नुम् तु भवत्येव, अतः नित्यः वर्तते। अतः नित्यत्वात् आदौ प्रवर्तते, परत्वात् चापि आदौ प्रवर्तते। नुम् यदि प्रवृत्तः तर्हि तु दीर्घो न भवति, यतोहि उपधायां तर्हि अकारः न लभ्यते, परन्तु नकारः एव लभ्यते। सम्यक्। इत्यतः आह किमाह, मूले उक्तं खलु, नाम नित्यात् परादपि नुमः प्राक् अप्तृन्तृच् इति दीर्घः, नाम नित्यः भवतु नाम परोऽपि भवतु नाम, तथापि अप्तृन्तृच् इत्यनेन दीर्घः आदौ भवत्येव इत्युच्यते। कुतः? कारणं तत्र प्रतिपदोक्तत्वान् नुम् इति उक्तं खलु। पश्यन्तु किं कथयति, अस्य विषयं, अस्य अर्थं कथयति अग्रे। अप्तृन्तृच् इति दीर्घस्य अपशब्दम् उच्चार्य विहितत्वादित्यर्थः, नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति खलु उच्यते। अतः प्रकृते तत्र नाम प्रतिपदोक्तत्वं यद्वर्तते, नाम प्रतिपदोक्तत्वात्, नाम प्रतिपदोक्तत्वम् अप्तृन्तृच् इत्यस्य एव वर्तते, अतः प्रतिपदोक्तस्य अत्र ग्रहणं स्यात्। परन्तु अत्र इदं द्रष्टव्यं वर्तते यत् प्रतिपदोक्तत्वं प्रकृते कथं निर्णयं? लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति तु अस्माभिः उच्यते, परन्तु यथा अस्माभिः पूर्वं प्रतिपदोक्तत्वमिदं भवति, लाक्षणिकमिदं भवति, नाम लाक्षणिकं नाम लक्षणैः यत् सिद्धं भवति, सूत्रैः यत् सिद्धं भवति तत् लाक्षणिकं भवति। प्रतिपदोक्तं नाम यत् साक्षात् सूत्रे एव पठितं भवति, लक्षणैः यस्य सिद्धिः न कृता भवति, साक्षात् निर्देशः यस्य कृतः भवति, तत् प्रतिपदोक्तम् इत्युच्यते। किं तथा एव अत्र प्रतिपदोक्तत्वस्य निर्णयः कर्तव्यः वा इत्येतस्मिन् विषये अपि चर्चा अत्र करिष्यते। सम्यक्। आम्, तर्हि एतावता किमुक्तं समाधानत्वेन मूले, नाम प्रतिपदोक्तत्वात्, नाम अप्तृन्तृच् इति दीर्घस्य अपशब्दम् उच्चार्य विहितत्वात्, नाम अप्तृन्तृच् इत्यत्र इति दीर्घस्य अर्थात् दीर्घविधायकस्य शास्त्रस्य तत्र, नाम दीर्घविधायके शास्त्रे अपशब्दम् उच्चार्य, नाम साक्षात् अपशब्दः तत्र उच्चारितः वर्तते, अतः उच्चार्य तत्र दीर्घः विहितः वर्तते। अतः तस्य प्रतिपदोक्तत्वं वर्तते, प्रतिपदोक्तत्वात् तस्य एव प्रवृत्तिः भवति, पश्चात् नुम् भवति इति भावः। प्रतिपदोक्तत्वात् नुम् इत्यस्य मूले कथितस्य विचारस्य। अतः किं भवति एतावता, तर्हि प्रतिपदोक्तत्वात् आदौ उपधादीर्घः प्रवर्तते, तदनन्तरं नुम् प्रवर्तते, तदनन्तरं नुमः अनुस्वारो भवति, परसवर्णत्वं भवति, स्वाम्पि इति रूपं सिद्ध्यति। परन्तु अत्र पुनः कश्चन विचारः कथयति।
ननु निरवकाशत्वं प्रतिपदोक्तत्वम् इति छदिरुपधिवलेर्ढञ् इति सूत्रे शेषाद्विभाषा इति सूत्रे च भाष्ये स्थितम् एवं खलु। वस्तुतः प्रतिपदोक्तत्वं किम् इति भाष्यकारेण उक्तं वर्तते। निरवकाशत्वं प्रतिपदोक्तत्वं, यस्य अवकाशः क्वापि नास्ति तस्य प्रतिपदोक्तत्वम् इति ग्राह्यं। वस्तुतः प्रतिपदोक्तत्वमेव न, अपवादत्वमपि भवति खलु। एवं खलु। नाम यस्य निरवकाशत्वं भवति तस्य तत् शास्त्रम् अपवादत्वमपि खलु प्राप्नोति। अतः तत्र आक्षिप्यते किम्, अप्तृन्तृच इति दीर्घस्तु न निरवकाशः खलु। अस्य तु नाम इति दीर्घः यः वर्तते तस्य निरवकाशत्वम् अस्ति इति तु नास्ति। कुतः? आपः इत्यत्र सावकाशत्वात्। आपः इत्यादिषु प्रथमा बहुवचने तत्र दीर्घं करोति एव खलु अप्तृन्तृच इति सूत्रम्। अतः क्व तस्य निरवकाशत्वं वर्तते? निरवकाशत्वं यदि नास्ति तर्हि तु तत्र अस्य निरवकाशत्वाभावात् प्रतिपदोक्तत्वमपि नास्ति, प्रतिपदोक्तत्वाभावाच्च नुमः अपेक्षा आदौ अस्य प्रवृत्तिरपि न स्यात्। एवं खलु कथयति। अतः अत्र नित्यत्वात् परत्वात् पूर्वं नुमागमे, अत्र आदौ तर्हि नित्यत्वात् परत्वात् आदौ नुमागमः एव स्यात्। तर्हि कथं दीर्घः? तथा चेत् उपधायाम् अकारः न लभ्यते चेत् दीर्घः कथं वा भवितुमर्हति इत्याशङ्क्य, नाम इति एताम् आशङ्कां पुरस्कृत्य इष्टापत्या परिहरति। इष्टं यदपेक्षितं तद् इष्टं प्रयोगं प्रति गच्छन् परिहारं कथयति। किं? निरवकाशत्वम् इत्यादि। मूले पश्यन्तु, निरवकाशत्वं प्रतिपदोक्तत्वम् इति पक्षे तु प्रकृते तद्विरहान्नुमेव इति। निरवकाशत्वं प्रतिपदोक्तत्वम् इति यद्भाष्ये उक्तं तं पक्षमादाय यदि वयमत्र प्रवर्तामहे तर्हि तु कथयति पक्षे तु प्रकृते तद्विरहात्, नाम निरवकाशत्वस्य विरहात्, निरवकाशत्वस्य अभावात्, नाम निरवकाशत्वमत्र न भवति। सम्यक्। नुमेव, तथा तु नुम् अत्र भवत्येव इति भावः। सम्यक्। अतः स्वम्पि इति रूपं सिद्धं भवति। समीचीनम्। अतः दीक्षितेन स्वयमपि इदमित्थन्तया निर्णयं दृढतया निर्णयं स्वीकृत्य नोक्तं वर्तते। यतोहि तत्र किम् इत्युच्यते, इति पक्षद्वयमपि तेन स्वीकृतं वर्तते। तत्र साक्षात् अपशब्दः तत्र पठितः इति कृत्वा पाठसामर्थ्यादेव तस्य प्रतिपदोक्तत्वं स्वीक्रियते यदि, तदा तु अत्र आदौ उपधः दीर्घः भवति इति। परन्तु निरवकाशत्वं प्रतिपदोक्तत्वम् इति यदि पक्षं स्वीकुर्मः तर्हि तु अप्तृन्तृचित्यस्य निरवकाशत्वं नास्ति। निरवकाशत्वं नास्ति चेत् प्रतिपदोक्तत्वमपि नास्ति, प्रतिपदोक्तत्वं नास्ति चेत् तर्हि उपधायाः वृद्धिरपि न भवति, नुमेव भवति। नुमि च सति उपधात्वेन अकारः न लभ्यते इति कृत्वा उपधः दीर्घोऽपि तत्र न भवति इति भावः। अतः स्वाम्पि स्वम्पिति उभयविधरीत्या अपि रूपाणि अत्र दर्शितवान् अस्ति एषः ग्रन्थकारः। सम्यक् इति कश्चन विचारः। तदेव अग्रे कथयन् अस्ति। दीर्घं बाधित्वा नुमि अनुस्वारपरसवर्णौ इति भावः। केचन अत्र अन्यथापि कथयन्ति। पश्यन्तु, केचित्तु अप्तृन्तृचिति दीर्घस्य निरवकाशत्वरूपप्रतिपदोक्तत्वाभावे अपि प्रतिपदविधित्वेन शीघ्रोपस्थितिकतया प्रथमं प्रवृत्तौ स्वाम्पि इत्येव युक्तमित्याहुः। नाम केचन तु नाम निरवकाशत्वं प्रतिपदोक्तम् इति कथयन्ति चेत् निरवकाशत्वरूपप्रतिपदोक्तत्वाभावे अपि, नाम अस्य निरवकाशत्वरूपप्रतिपदोक्तत्वं यद् भवति, नाम निरवकाशत्वं प्रतिपदोक्तत्वम् इति खलु यदुक्तं, तस्य अभावे अपि, नाम तद् सिद्धान्तं न स्वीकुर्वन्तः
प्रतिपदविधित्वेन शीघ्रोपस्थितिकतया नाम प्रतिपदविधिः कृतः एव अस्ति खलु, नाम साक्षात् अप् इति शब्दः पठितः एव अस्ति खलु। अतः वस्तुतः अत्र निरवकाशत्वरूपप्रतिपदोक्तत्वाभावे अपि इति उक्तं खलु, तत्र प्रतिपदोक्तत्वभावे अपि इति वक्तव्यमिति कथयामि, अथवा प्रतिपदोक्तत्वे अपि इति कथनीयम् इति चिन्तयामि अहम्। अभावः नाम तादृशः अभावः नाम तस्य निरवकाशत्वं प्रतिपदोक्तत्वम् इति किं विकल्पेन उच्यते वा अयं विचारः? विकल्पेन उच्यते चेत् तर्हि तु रूपद्वयमपि आयास्यत्येव वा न वा? परन्तु तस्य विकल्पविषये तु नाम सः सिद्धान्तः वैकल्पिकः, निरवकाशत्वं प्रतिपदोक्तत्वम् इति सिद्धान्तः वैकल्पिकः इति तु न उक्तं खलु। मूले इति पक्षे इति उक्तं, तर्हि एतेन ज्ञायते निश्चयेन अत्र पक्षद्वयं वर्तते प्रातिपदिकत्वस्य ग्रहणे, तथा चेत् रूपद्वयं तु भविष्यत्येव। परन्तु व्याख्याता यत् कथयति किम्, अभावे अपि प्रतिपदविधित्वेन शीघ्रोपस्थितिकतया साक्षात् अत्र पदमेव पठितं वर्तते, अतः प्रतिपदोक्ततया पदस्य अप् इत्यस्य शब्दस्य वा पदस्य वा तत्र साक्षात् पाठः एव कृतः वर्तते इति कृत्वा तस्य शीघ्रम् उपस्थितिः भवति। नाम प्रथमं प्रवृत्तौ नाम शीघ्रोपस्थितिकतया आदौ प्रवृत्तिः भवति, स्वाम्पि इत्येव युक्तं नाम स्वाम्पि इत्येव रूपं भवति इति आहुः इति केचन कथयन्ति। अतः तादृशात् सर्वस्मादपि विवादात् बहिरागत्य पक्षद्वयमपि दीक्षितेन मूले तत्र स्थापितं वर्तते। नाम एतादृशाः विवादाः तत्र भवन्ति यत्र भाष्ये इदमित्थन्तया साक्षात् नोक्तं वर्तते, किञ्चित् इङ्गितं प्रदत्तं भवति, तदिङ्गितमादाय विद्वांसः तत्र ऊहां कृत्वा निर्णयं कुर्वन्ति इति भावः। सम्यक् इति पान्ताः परन्तु एकवारम् अस्य सर्वाणि रूपाणि वदामः। एवं तर्हि प्रकृते स्वप् स्वब् स्वपि स्वं स्वाम्पि स्वम्पि नाम मतभेदेन रूपद्वयं बहुवचने एवं खलु। सम्बोधनं हे स्वप् हे स्वब् हे स्वपि हे स्वाम्पि हे स्वम्पि। द्वितीया स्वप् स्वब् स्वपि स्वाम्पि स्वम्पि। तृतीया स्वपा। द्विवचने कथयति व्याख्याता अपोभि इति सूत्रं पूर्वं पठितं वर्तते हलन्तस्त्रीलिङ्गप्रकरणवेलायाम् एवं खलु। तस्य अत्रापि प्रवृत्तिरस्ति इति कृत्वा स्वप्भ्याम् इत्यवस्थायां पकारस्य दकारादेशः एवं खलु। अतः स्वद्भ्याम् इति रूपं भवति। यत्र यत्र भकारादिः प्रत्ययः भविष्यति तत्र सर्वत्र अयं दकारादेशः द्रष्टव्यः। बहुवचने भिसि स्वद्भिः इति रूपं। तर्हि तृतीया स्वपे स्वद्भ्यां स्वद्भिः। सम्यक्। स्वद्भ्यः पञ्चमी, स्वपः स्वद्भ्यां स्वद्भ्यः षष्ठी, स्वपः स्वपोः स्वपाम् एवं खलु। सप्तमी स्वपि स्वपोः स्वप्सु इति रूपम् इति इमानि रूपाणि अत्र ज्ञेयानि इति पान्ताः। नाम पकारान्तेषु अत्र अयं विषयः सम्पन्नः, पकारान्ताः शब्दाः अत्र सम्पन्नाः इति भावः। अग्रे गच्छामः। अग्रे तत्र अथ षकारान्ताः निरूप्यन्ते इति कथयति ग्रन्थकारः। व्याख्याता कथयति अथ षकारान्ताः निरूप्यन्ते। सम्यक्। पकारानन्तरं कपै शर् आम् षकारान्तानामेव साक्षात् ग्रहणं कृतं वर्तते। षकारान्ताः नपुंसकलिङ्गे न स्वीकृताः न स्युः चेदपि अप्रसिद्धाः स्युः। अतः अस्तु कथयति धनुश्शब्दं व्युत्पादयति धनेरिति मूले उक्तं खलु।
मूले किमुक्तम् अर्तिप्रुवपि इत्यादिना धने रुस् इति। एतां पङ्क्तिं व्याख्याता व्याख्याति कथयति। तत्र जने रुसिः इत्यतः उसिः इति अनुवर्तमाने अर्तिप्रुवपि यजितनि धनि तपिभ्यो नित् इति औणादिकसूत्रेण अर्तिप्रु इत्यादि औणादिकसूत्रं प्रति जने रुसिः इत्यतः उसि इति अनुवर्तते इति भावः। उस् तस्य अवशिष्यते इति भावः। सम्यक् कथयति। तर्हि एतेन औणादिकसूत्रेण केन अर्तिप्रुवपि इत्यादिना औणादिकसूत्रेण धनधान्ये इत्यस्मात् धातोः उस् प्रत्ययः इत्यर्थः। नाम उस् इति प्रत्ययो भवति इति। अतः तत्र धन उस् धनुस् धनधान्ये इति नकारान्तः धातुः। सम्यक् धनुस् इति आयाति। कथयति प्रत्ययावयवत्वात् सस्यषत्वे धनुःशब्दः न आदेशप्रत्यययोः इत्यनेन इति भावः। यतोहि उस् इति प्रत्ययः तस्य अवयवभूतश्च स च इणः परतः वर्तते, अतः षत्वं भवति। कथयति तस्मात् स्वमोर्लुकु, तस्मात् सु अपि च अम् इत्यनयोः लुक् भवति। का स्थितिः जायते? धनुष् इति स्थितिः जायते। एवं खलु। कथयति तत्र षकारस्य कथं रुत्वम् इत्यतः, नाम धनुः इति रूपं साधनीयं खलु प्रथमपुरुषस्य एकवचने। तर्हि तत्र विसर्गः अपेक्षितः, परन्तु षकारस्य स्थाने विसर्गः कथं वा भवेत्? सम्यक् तदेव उच्यते। तत्र षकारस्य कथं रुत्वम् इत्यत आह षत्वस्येति इति। मूले उक्तं षत्वस्य असिद्धत्वात् रुत्वम् इति। आदेशप्रत्यययोः इत्यनेन यत् षत्वं विहितं तद् ससजुषोरुः इत्यस्य दृष्टौ असिद्धं वर्तते। एवं खलु। ससजुषोरुः इति तु तत्र एवं सकारमेव पश्यति, तस्य दृष्टौ औणादिकव्यवस्था च सिद्धा वर्तते। यतोहि औणादिकी व्यवस्था अष्टाध्याय्यां पूर्वं वर्तते, तृतीयाध्याये वर्तते। एवं खलु। कथमिदं वक्तुं शक्यते? यतोहि औणादिसूत्राणि तु शाकटायनेन प्रणीतानि, भिन्नः सः ग्रन्थः, तर्हि तृतीयाध्याये कुतः इति चेत् शाकटायनस्य एतेषां सूत्राणां कृते सूत्रकारेण स्थानं तृतीयाध्याये दत्तं वर्तते, औणादयो बहुलम् इत्युक्त्वा इति भावः। सम्यक्। तर्हि किं कथयति? तर्हि नाम अस्य दृष्टौ तत्र सकारः वर्तते, अतः ससजुषोरुः इत्यनेन रुत्वं विधीयते। का स्थितिः लभ्यते? धनुर खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः धनुः इति रूपं सिद्धं भवति। धनुरिति अग्रे कथयति व्याख्याता रोरुपधायाः इति दीर्घस्तु न रेफान्तस्य अधातुत्वात्। रोरुपधाया दीर्घ इकः इत्यनेन अत्र उकारस्य दीर्घस्तु न शङ्कयः। कुतः? यत् रेफान्तम् अत्र यद् वर्तते तस्य धातुत्वं नास्ति। धातुत्वम् अपेक्षितं रोरुपधाया दीर्घ इकः इत्यनेन यदि इकः दीर्घः कर्तव्यः तर्हि। अतः धनुः इत्यत्र ह्रस्वः उकारः एव इति भावः। सम्यक्। अग्रे कथयति धनुषीति। द्विवचने आदौ द्विवचनस्य रूपं साधनीयं खलु। धनुषी इति धनुषी। तत्र धनुष् इत्यस्मात् औ प्रत्ययः, तस्य स्थाने शी इति आदेशः, शी इत्यस्य इ इति अवशिष्यते। अतः धनुष् धनुषी इति द्विवचने रूपं सिद्धं भवति। बहुवचने धनुषि इति वर्तते बहुवचने। खलु।
तत्र कथं धनुषशब्दः भवति खलु, जस् प्रत्ययः, तस्य स्थाने कः आदेशः? शि, जश्शसोः शि, धनुष इ। सम्यक्। इदानीं प्रकृते धनुष इ इत्यवस्थायां तत्र नपुंसकस्य झलचः इत्यनेन नुमागमः, एवं खलु। धनु न ष इ। सम्यक्। अग्रे मूले उच्यते किं? सान्तमहतस्संयोगस्य इति दीर्घः। एवं खलु। सान्तमहतस्संयोगस्य इत्यनेन उकारः यः वर्तते तस्य दीर्घः धनु न ष इ। समीचीनं। ततः किं? तत्र नश्चापदान्तस्य झलि, व्याख्याता कथयति नश्च इति अनुस्वारः, नश्चापदान्तस्य झलि इत्यनेन अनुस्वारो भवति वा न वा? अपि च तत्र विशेषः विचारः इतोपि अस्ति अग्रे। इदानीं नुम् मध्ये आगतः अस्ति खलु, तर्हि नुमः व्यवधानकारणात् इदानीं षकारस्य नाम तत्र षकारः न तिष्ठति। यतोहि धनु इत्यत्र नकारोत्तरवर्ती यः उकारः वर्तते ततः परतः सकारस्य प्रत्ययावयवस्य षत्वम् आदेशप्रत्ययोः इत्यनेन भवति स्म। परन्तु अधुना नुमाव्यवधानं कृतमस्ति। नुमाव्यवधाने सति पुनः इदानीं षत्वं न स्यात्। तर्हि का स्थितिः लब्धा? सान्तमहतसंयोगस्य इत्यनेन दीर्घो विकृतः वर्तते। का स्थितिः लब्धा? धनु न स इ। परन्तु नुमः व्यवधाने सत्यपि षत्वं येन भवति तत् सूत्रं स्मारयन् अस्ति। किं कथयति? नुं विसर्जनीय षर्व्यवायेऽपि इति षत्वम् इति षत्वम् इत्युच्यते। सम्यक्। तर्हि पश्यन्तु, तत्र नुमः व्यवधाने सत्यपि प्रकृतिषत्वं भवति। अतः का स्थितिः जायते? धनु न ष इ। नकारस्य अनुस्वारः तु कृतः धनु ष इ, धनुषि इति रूपं बहुवचने सिद्धं भवति। सम्यक्। आं, तर्हि प्रथमायां कथं रूपाणि? धनुः, धनुषि, धनुषि। संबोधने हे धनुः, हे धनुषि, हे धनुषि। तृतीयाविभक्तेः द्वितीयायां समानानि एव रूपाणि धनुः, धनुषि, धनुषि। तृतीयाविभक्तेः एकवचने रूपं मूले प्रदीयते धनुषा खलु। टाप् प्रत्ययः भवति, तस्य आ इति आयाति धनुषा। भ्यामि परतः धनुर्भ्याम्, एवं खलु। ससजुषोरुः इति भविष्यति, यतोहि तत्र इदमस्ति खलु, किमित्युच्यते, पदसंज्ञाविधायकं सूत्रमस्ति खलु। किं तद्? स्वादिषु सर्वनामस्थाने इत्यनेन पदान्ते लभ्यते सकारः। अतः ससजुषोरुः इत्यनेन सकारान्तस्य अत्र अस्य ऋत्वं भवति। अतः धनुर्भ्याम् इति रूपं भवति। सम्यक्। अग्रे बहुवचने धनुर्भिः, तर्हि चतुर्थी धनुषे, धनुर्भ्यां, धनुर्भ्यः। पंचमी धनुषः, धनुर्भ्यां, धनुर्भ्यः। षष्ठी धनुषः, धनुषोः, धनुषां। सप्तमी धनुषि, धनुषोः, धनुषु। एवं किल। वाशरि इत्यनेन विसर्गेण विकल्पेन विसर्गे सति धनुषु, धनुषु इति रूपद्वयेन लप्स्यते। सम्यक्। अग्रे कथयति मूले एवं चक्षुर्हविरादयः। सम्यक्। तत्र चक्षुविषये व्याख्याता कथयति चक्षेषिच्च। यद्यपि मूले इदं नोक्तं तथापि वयं पश्यामः, व्याख्याता कथयन्नस्ति अतः पश्यामः। कथयति चक्षेषिच्च नाम चक्षधातुः यः वर्तते
तस्मात् उस् प्रत्ययः भवति, स च षित् भवति। कथयति षित्वेन सार्वधातुकत्वात् क्षायादेशो न, एवं खलु। चक्षिं व्यक्तायां वाचि इति धातुः भवति, चक्षिणः ख्याय इत्यनेन क्षाय इति आदेशः न भवति। ख्याय वा क्षाय वा इति तिङन्ताधिकारे स्फुटीभविष्यति अदादौ। अस्तु, तत्र च इतोपि स्फुटीभविष्यति यत् उसः षित्वं कुतः विधीयते, नाम उस् इति प्रत्ययस्य षित्वं कुतः विधीयते। अत्र उक्तमेव विशेषेण विस्तरेण अग्रे इतोपि स्फुटीभविष्यति। भवतु नाम अर्चि शुचि हुसृपि इत्यादिना हुधातोः रिस् नाम नाम एकक्षणं हविः धातोः विषये इदानीम् आरब्धवान् अस्ति। इतः पूर्वं चक्षुष इति शब्दः सिद्धो वा न वा? चक्षधातुः खलु, उस् प्रत्ययः विधीयते। चक्षुष, आम्, आदेशप्रत्ययोः इत्यनेन षत्वं विधीयते। चक्षुष इति रूपं सिद्धं भवति, धनुष इतिवत्। इदानीं हविशब्दः अपि मूले उक्तः खलु, तद्विषये अपि कथयन्नस्ति। किम्? अर्चि शुचि हुसृपि, पश्यन्तु तत्र हुसृपि हु इति हुदानादनयोः इति धातुः पठितः वर्तते। कथयति इत्यादिना हुधातोरिस्, नाम हुधातोः इस् इति प्रत्ययः विधीयते। कथयति सार्वधातुकार्धधातुक इति गुणः, नाम हु इति इत्यत्र यः उकारः वर्तते तस्य गुणः भवति हो इस्। कथयति अवादेशः हव् इस्, हविस्। सम्यक्। कथयति आदिना सर्पिरादयो ग्राह्याः इति। तत्र सृ धातोः तत्र सृप् इत्यपि वर्तते खलु, सृप् इस् औणादिकसूत्रे सृप् इस् गुणः, लघुपदगुणः, सर्प् इस् सर्पिस्, षत्वं सर्पिष्। नाम मूले आदिशब्दः यः प्रयुक्तः, क्व चक्षुर्हविरादयः, तर्हि तेन सर्पिरादयः व्याख्याता पुनः आदिग्रहणं कुर्वन् अस्ति। सर्पिरादयः नाम अन्येपि एतादृशाः शब्दाः षकारान्ताः नपुंसकलिङ्गे सन्ति, तेऽपि ग्राह्याः इति भावः। सम्यक्। अस्तु, तर्हि तदेव चक्षुषवदेव रूपाणि भवन्ति, तथापि एकवारं वदामः। नैव, धनुषवदेव रूपाणि भवन्ति, तथापि एकवारं वदामः। चक्षुष इत्यस्य आदौ वदामः। चक्षुः, चक्षुषी, चक्षुंषि। सम्बोधनं हे चक्षुः, हे चक्षुषी, हे चक्षुंषि। तृतीया चक्षुषा, चक्षुर्भ्यां, चक्षुर्भिः। द्वितीया अपि पूर्वदेव, चक्षुः, चक्षुषी, चक्षुंषि। ततः अग्रे सम्बोधनं तृतीया खलु भवति, चक्षुषा, चक्षुर्भ्यां, चक्षुर्भिः। चक्षुषे, चक्षुर्भ्यां, चक्षुर्भ्यः। चक्षुषा पञ्चमी खलु, चक्षुषः, चक्षुषोः, चक्षुर्भ्यां, चक्षुर्भ्यः। षष्ठी चक्षुषः, चक्षुषोः, चक्षुषां। सप्तमी चक्षुषी, चक्षुषोः, चक्षुः षु, चक्षुषु। एवं रूपद्वयं। सम्यक्। एवञ्च सर्पिः, नैव, हविः। कथं रूपाणि? हविः, हविषी, हवींषि। हविः, हविषी, हवींषि। एवं खलु। सम्बोधनं द्वितीया अपि हविः, हविषी, हवींषि। सम्बोधनं नाम हे हविः, हे हविषी, हे हवींषि। तृतीया, अस्तु, हविषा, हविर्भ्यां, हविर्भिः। हविषे, हविर्भ्यां, हविर्भ्यः। हविषः, हविर्भ्यां, हविर्भ्यः। पञ्चमी। षष्ठी हविषः, हविषोः, हविषां। सप्तमी हविषि, हविषोः, हविषु, हविषु इति रूपद्वयम्। व्याख्यात्र सर्पिः इत्यपि उक्तः, नाम घृतार्थे सर्पिः इति उच्यते खलु। एवं खलु। तत्र सर्पिः, सर्पिषी, सर्पींषि। हे सर्पिः, हे सर्पिषी, हे सर्पींषि। सर्पिः, सर्पिषी, सर्पींषि। तृतीया सर्पिषा, सर्पिर्भ्यां,
सर्पिर्भिः एवं खलु चतुर्थी, सर्पिषे सर्पिर्भ्यां सर्पिर्भ्यः पञ्चमी, सर्पिषः सर्पिर्भ्यां सर्पिभ्यः षष्ठी, सर्पिषः सर्पिषोः सर्पिषां सप्तमी, सर्पिषि सर्पिषोः सर्पिषु सर्पिषु। सम्यक्। इति षकारान्ताः केचन विशिष्टाः शब्दाः अत्र उक्ताः। अधुना अग्रे षकारान्तेषु अन्यः कश्चन शब्दः उच्यमानः वर्तते। व्याख्याता तत्र इङ्गितं करोति पिपठिषतेः क्विबिति इति। मूले अवलोक्यताम्। पिपठिषतेः क्विप् कथयति रोरुपधाय इति दीर्घः। अस्तु, आदौ व्याख्याता कथयति नाम पिपठिषतेः क्विपि का स्थितिः लभ्यते, कथम् अत्र षकारान्तः शब्दः मूलतः लभ्यते इति पश्यति। यद्यपि अयं शब्दः पूर्वमपि अस्माभिः पठितः वर्तते हलन्तपुल्लिङ्गप्रकरणे। नाम एतादृशाः शब्दाः पुल्लिङ्गे पिपठीः इति इत्यादीनि रूपाणि साधितानि खलु। पिपठीः, पिपठिषौ, पिपठिषः। तद्वत् अत्र नपुंसकलिङ्गे अपि तस्य षकारान्तस्य सिद्धिः उच्यमानः वर्तते। कथयति पठव्यक्तायां वाचि सन्, नाम पठ इति धातोः ठकारान्तः यः धातुः तस्मात् तत्र सन् प्रत्ययः विधीयते। धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन सः सन् प्रत्ययः विधीयते। का स्थितिः जाता? पठ स, सनः स अवशिष्यते, इट् सनः इडागमः आर्धधातुकस्य इडवलादेः इत्यनेन। पठ ईस द्वित्वं, नाम धातोः द्वित्वं संज्ञङोः इत्यनेन। पठपठ ईस हलादिशेषः पपठ ईस अभ्यास अकारस्य इत्वं संज्ञतः इत्यनेन अग्रे पठिष्यते तत्सूत्रं। पिपठ ईस प्रत्ययावयवत्वात् षत्वं, नाम सनः सकारस्य षत्वं भवति आदेशप्रत्यययोः इत्यनेन। अतः पिपठ इष पिपठिष कथयति स्नाद्यन्ता इति धातुत्वं, नाम स्नाद्यन्ता धातवः इत्यनेन सूत्रेण धातुत्वम् अत्र भवति। सम्यक्। ततः पिपठिष इति धातुः भवति। कथयति पिपठिष इत्यस्मात् क्विप्, अस्मात् धातोः अत्र क्विप् इति प्रत्ययो भवति। सम्यक्। तर्हि पिपठिष कथयति अतोलोपः, नाम क्विपि परतः अतोलोपः इत्यनेन पिपठिष इत्यत्र षकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपो भवति इति भावः। कथयति पिपठिष् इत्यस्मात् स्वमोर्लुकि, पिपठिष् इति यः शब्दः तस्मात् सुप्रत्ययः तस्य लुक् भवति। एवं खलु। नपुंसकलिङ्गे कथं प्रयोगः इति कदाचित् शङ्का स्यात्। इति चेत् मित्रम् इत्यादयः शब्दाः नपुंसके प्रयुज्यन्ते खलु, तेषां विशेषणत्वेन इदं प्रयोक्तुं शक्यम्। अस्तु, अग्रे कथयति षत्वस्य असिद्धत्वात् ऋत्वम् इति। तदेव यथा पूर्वं तद्वदेव, नाम षत्वस्य असिद्धत्वं भवति, अतः ससजुषोरुः इत्यनेन ऋत्वं भवति, विसर्गः भवति। सम्यक्। तर्हि किम् आयातम् एतावता? पिपठिः इति आयातं खलु, नैव ऋत्वे इति पिपठिर् इति आयातं खलु। कथयति एतावत् सिद्धवत् कृत्य आह, नाम एतावतीं प्रक्रियां सिद्धां मत्वा कथयति। किं कथयति? रोर् इति दीर्घ इति मूले पश्यन्तु, रोरुपधाय दीर्घैकः, इदानीं धातुत्वं वर्तते एव खलु। अतः तदेव मूले कथयति रोः इति दीर्घः, नाम रोरुपधाय इत्यनेन दीर्घो भवति। अतः पिपठिर् इत्यत्र तत्र ठकारोत्तरवर्ती यः इकारः तस्य दीर्घो भवति, अतः पिपठीर् इति भवति। रेफस्य विसर्गः पिपठीः इति मूले पिपठीः इति रूपं सिद्धं भवति नपुंसकलिङ्गे अपि प्रथमपुरुषस्य प्रथमाविभक्तेः एकवचने। सम्यक्। द्विवचने व्याख्याता
इङ्गितं करोति। पिपठिषी इति मूले पश्यन्तु, पिपठिषी इति कथयति औङ्श्यां रूपम् इति। औ परतः भवति, तस्य स्थाने शी इति भवति। अतः पिपठिष इ मेलनीयं, तावदेव। पिपठिषी इति इति द्विवचने रूपम्। सम्यक्। ततः तत्र अग्रे कश्चन विशेषः उच्यमानः वर्तते। व्याख्याता कथयति सौ विशेषमाः अल्लोपस्येति। सौ नाम सुप्रत्यये परतः तु विशेषः उक्तः खलु? नैव, प्रायः सुप्रत्यये परतः पिपठीः इति यद्रूपं साधितं तत्रैव विशेषम् इतोपि कथयन्नस्ति, द्विवचनस्य रूपम् उक्त्वा। अल्लोपस्येति पश्यामः, पङ्क्तिः अस्ति खलु मूले, किं कथयति? अल्लोपस्य स्थानिवत्वात् झलन्तलक्षणो नुम्ना इति। परन्तु नुम् तु भोः बहुवचनस्य खलु विषयः। अत्र प्रायः लेखनदोषः जातः वर्तते। शौ विशेषमाः इति वा वक्तव्यं, जश्शसोः शिः इति तत्र जसि परतः अयं विशेषः उच्यमानः वर्तते। अतः भवतां टीकायामपि एषः दोषः यदि स्यात् तर्हि सः परिष्करणीयः इति चिन्तयामि। यतोहि सुप्रत्यये परतः तु नुमः प्रसङ्गः एव नास्ति। सर्वनामस्थानपरकत्वम् अपेक्षितं सुडनपुंसकस्य इत्यनेन च नपुंसके विद्यमानस्य सुटः सर्वनामस्थानसंज्ञा न भवत्येव खलु। शि इत्यस्य तु भवति, शि सर्वनामस्थानम् इति विशेषविहितत्वात्, एवं खलु। अतः शौ विशेषमाः इति अत्र वक्तव्यं। सम्यक्। अस्तु, तर्हि पिपठिष इत्यवस्थायाम् अस्मात् शब्दात् जस् प्रत्ययः अथवा शस् प्रत्ययः, तयोः स्थाने शि इति आदेशः जश्शसोः शि इत्यनेन पिपठिष इ इति अवशिष्यते। सम्यक्। पिपठिष इ इत्यवस्थायां तदेव कथयति, अल्लोपस्य स्थानिवत्वात्, नाम परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये, अल्विधौ अपि स्थानिवद्भावः भवति इति उच्यते खलु। अतः पिपठिष इत्यत्र यः अकारः लोपितः सः स्थानिवद्भावेन अत्र तिष्ठति मध्ये। अल्लोपस्य स्थानिवत्वात् झलन्तलक्षणो नुम्न, एवं खलु। नाम झलन्तलक्षणः नुम् तु न भवति, केन? नपुंसकस्य झलचः इत्यनेन, एवं खलु। कथयति बेभिधशब्दनिरूपणे व्याख्यातम् एतद् अनुपदमेव प्राक्, नाम अयं विचारः यथा एवमेव पूर्वं व्याख्यातः वर्तते। कथयति स्वविधौ स्थानिवत्वाभावात् अजन्तलक्षणोऽपि नुम्न इति। नाम स्वविधौ स्थानिवद्भावो न भवति इति बेभिधि इत्यत्र अस्माभिः विस्तरेण चर्चितमस्ति, एवं खलु। यदा तत्र दकारान्ताः अस्माभिः पठिताः शब्दाः तदा, एवं खलु। अतः स्वविधौ स्थानिवद्भावः न भवति इत्येतस्मिन् विषये यत् पूर्वमुक्तं तत् स्मर्तव्यं। किं तत्र उक्तम्? अल्लोपस्य स्थानिवत्वमाश्रित्य मित्वात् अन्त्यात् अचः परः प्रवर्तमानो हीनं दकारोपरितनस्य अकारलोपलक्षितदेशस्य उपरि प्रवृत्तिमर्हति, तथा च लोपस्थानीभूतस्य स्वस्य एव अत्र नुम् विधिः। तस्मिन् कर्तव्ये अल्लोपस्य स्थानिवत्वं न सम्भवति, स्थान्यपेक्षया पूर्वस्य एव विधौ अचः परस्मिन् इत्यस्य प्रवृत्तेः। स्थानिवत्सूत्रमपि स्थानीभूतस्य स्वविधौ कार्यविधौ न प्रवर्तते, अनुद्विधौ इति निषेधात् इत्यर्थः। अचः परस्मिन् इति सूत्रे पूर्वविधौ इत्यपनीय अपरविधौ इति वक्तव्यं, स्वविधौ स्थानिवत्वार्थमिति वार्तिकं तु भाष्ये प्रत्याख्यातमित्यदोषः। अतः सः विचारः अस्माकं बुद्धौ उपस्थितः भवेत्। साक्षात् स एव विचारः अत्र अस्ति, नास्ति अन्यः विषयः। अतः बहुवचने पिपठिषि
इति रूपं नाम नुं न भवति झलन्तलक्षणमपि नुं न भवति अजन्तलक्षणमपि नुं न भवति पिपठिषि इति रूपं भवति अग्रे कथयति पिपठीर्भ्याम् एवं खलु तदेव रोर्वधः दीर्घैक इत्यनेन दीर्घः अत्रापि भवति पिपठिष्भ्यामि परतः परन्तु अन्यानि रूपाणि अपि वदामः अत्र तर्हि प्रथमा कथं पिपठीः पिपठिषी पिपठिषी पिपठिषि सम्बोधनं हे पिपठीः हे पिपठिषि हे पिपठिषि द्वितीया पिपठीः पिपठिषि पिपठिषि तृतीया पिपठिषा पिपठीर्भ्यां पिपठीर्भिः एवं खलु चतुर्थी पिपठिषे पिपठीर्भ्यां पिपठीर्भ्यः पञ्चमी पिपठिषः पिपठीर्भ्यां पिपठीर्भ्यः षष्ठी पिपठिषः पिपठिषोः पिपठिषां सप्तमी पिपठिषि पिपठिषोः पिपठिषु पिपठिषु इति रूपद्वयम् इति शान्ताः व्याख्याता च कथयति इति षकारान्ताः सम्यक् सकारान्ताः अन्तिमप्रकारयुक्ताः शब्दाः अग्रिमे पाठे व्याख्यास्यन्ते अग्रिमपाठः मन्ये अन्तिमः पाठः भविष्यति अत्रैव अद्यतनपाठम् उपसंहरामः मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे 13 एषः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः